गायत्रीकवचं नारदोवाच स्वामिन् सर्वजगन्नाथ संशयोऽस्ति मम प्रभो। चतुष्षष्टिकलाभिज्ञपातकाद्योगविद्वर मुच्यते केन पुण्येन ब्रह्मरूपः कथं भवेत्। देहश्च देवतारूपो मन्त्ररूपो विशेषतः। कर्म तच्छोत्रुमिच्छामि न्यासं च विधिपूर्वकम्। ऋषिश्छन्दोदिदैवं च ध्यानं च विधिवत् प्रभो। नारायणोवाच अस्त्येकं परमं गुह्यं गायत्रीकवचं तथा पठनाद्धारणान्मर्त्य सर्वपापैः प्रमुच्यते। सर्वां कामानवाप्नोति देवी रूपश्च जायते। गायत्रीकवचस्यास्य ब्रह्मविष्णुमहेश्वराः। ऋषयो ऋग्यजुस्सामाथर्वछन्दांसि नारद ब्रह्मरूपा देवतोक्ता गायत्री परमा कला। तद्बीजं भर्ग इत्येषा शक्तिरुक्ता मनीषिभिः। कीलकञ्च देह प्रोक्तं मोक्षाद्धे विनियोजनम्। चतुर्भिः हृदयं प्रोक्तं त्रिभिर्वर्णैः शिरस्मृतं। चतुर्भिः स्यात् शिखा पश्चात्त्रिभिस्तु कवचं स्मृतं। चतुर्भिर्नेत्रमुद्दिष्टं चतुर्भिः स्यात् तदस्त्रकम्। अध ध्यानं प्रवक्ष्यामि साधकाभीष्टदायकम्। मुक्ता विद्रुमहेमनीलधवलच्छायैर्मुखैस्त्रीक्षणैः युक्तामिन्दुनिबद्धरत्नमकुटां तत्त्वाद्धवर्णात्मिकां गायत्रीं वरदाभयां कुसकसाः कपालं गदां। शङ्खचक्रमथारविन्दयुगलं हस्तैर्वहन्तीं भजे। गायत्री पूर्वतः पातु सावित्री पातु दक्षिणे। ब्रह्मसन्ध्या तु मे पश्चादुत्तरायां सरस्वती। पार्वती मे दिशं रक्षेत् पावकीं जलसायिनी। यातु धानीं दिशं रक्षेत् ध्यातु धानभयङ्करी। पावमानीं दिशं रक्षेत् पवमानविलासिनी। दिशं रौद्रीं च मे पातु रुद्राणी रुद्ररूपिणी। ऊर्ध्वं ब्रह्माणि मे रक्षेदधास्ताद्वैष्णवी तथा। एवं दशदिशो रक्षेत् सर्वाङ्गं भुवनेश्वरी। तत्पदं पातु मे पादो जङ्घे मे सवितुः पदं। वरेण्यं कटिदेशे तु नाभिं भर्गसथैव च। देवस्य मे तद्धृदयं धीमहीति च गल्लयोः। धियः पदं च मे नेत्रे यः पदं मे ललाटकं। नः पदं पातु मे मूर्ध्नि शिखायां मे प्रचोदयात्। तत्पदं पातु मूर्धानं सकारः पातु फालकम्। चक्षुषी तु विकारार्णो तुकारस्तु कपोलयोः। नासापुटं वकारार्णो रकारस्तु मुखे तथा।